नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा देयं दाम्ना स्वेन सदा निरस्तकुहगं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यदेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुगामृत अमृतस्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानदोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपम् अदितितीर्षदां तमोन्दं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्कयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारगः वेदवेद्यं परं ब्रह्म भासतां पुरदो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् वजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेदवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अद त्रयस्त्रिंशत्तमोऽध्यायः। मैत्रेय उवाच एवं निशम्य कपिलस्य वजो जनित्री सा कर्दमस्य दयिता किल देवहूतिः विस्रस्तमोकपडला तमभिप्रणम्य तुष्टावतत्त्वविषयाङ्गितसिद्धिभूमिं। देवहूतिरुवाच अदाप्यजोन्दः सलिले शयानं भूतेन्द्रियार्थान्ममयं बभुत्स्ते गुणप्रवाहं सदशेषबीजं दध्यौ स्वयं जठर जबजादः स एव विश्वस्य भवान् विदत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनीको विददाभिधन्ति आत्मेश्वरो तर्क्य सहस्रशक्तिः सत्वं वृदो मे जडरेण नाथ कथं नु यस्योदर एतदासीत् विश्वं युगान्ते वडपत्र एकः शेदे स्म माया शिशुरङ्कृपानः त्वं देहतन्त्रप्रशमाय प्राप्नां निदेशभाजां च विभो विभूदये यदावतारास्तव सुगरादय तदायम् अप्यात्मपदोपलब्धये यन्नामधेय श्रवणानुकीर्तना उल्प्रह्वाणाद्यल् स्मरणादभिक्वचित् श्वद्वापि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नु दर्शनात् अहो बदश्वपचदो गिरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते बुस्तपस्ते जुहुवुः सन्नुमार्या बर्मानुचूर्णाम गृह्णन्ति ये ते तं त्वामकं ब्रह्म परं पुमांसं प्रत्यक्स्तोत्रस्यात्मनि संविवाम्यं स्वतेजसा ध्वस्तगुणप्रवाहं वन्दे विष्णुं कपिलं वेदगर्भम्। मैत्रेय उवाच ईडितो भगवानेवं कपिलाख्या परः पुमान् वाजा विक्लवयेत्याग मातरं मातृवत्सलः। कपिल उवाच मार्गेणानेन मादत्ते सुसेव्येनो निदेन मे आस्तिदेन परां काष्ठाम्
अचिरारवरोत्स्यसि श्रद्धस्त्वयि तन्मदं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन मामभवं याय मृत्युमृच्छन्त्यतद्विदः मैत्रेय उवाच इति प्रदर्श्य भगवान् सदीं तामान्मदो गतिं स्वमात्रा ब्रह्मवादिन्या कपिलोऽनुमदो ययौ सा चाभित्तनयोक्तेन योगादेशेन योगयुक् तस्मिन्नाश्रम आपीडे सरस्वत्या समाहिताः अभीष्णावगः पिशान् गडीर्जडलान् कुटिलाळगान् आत्मानं चोग्रतपसा बिभ्रतीचीरिणं कृशं प्रजापते कर्दमस्य तपो योग विजृम्भितं स्वगार्हस्थ्यमनौपम्यं परार्थ्यं वैमानिककरपि पयःफेने निभाषय्या दान्दारुक्म परिच्छदाकाम् आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वस्थस्फटिककुड्येषु महामारदकदेषु च रत्नप्रदीपा आभान्ति ललना रत्नसंयुधाः गृहोद्यानं कुसुमिदै रम्यं बह्वमरद्रुमैः कूजद्विहङ्गमिथुनं गायन्मत्तमधुव्रतं यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्यामूलस्तगन्धिन्यां कर्दमेनोपलालितं हित्वा तदीप्सितं तमम् अपाखण्डं मयोषितां किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरां वनं प्रव्रजिते पर्या वपत्यविरहादुरां ज्ञानतत्त्वाप्यभूनष्टे वत्से गौरिव वत्सलां तमेव ध्यायति देवम् अपत्यं कपिलं हरिं बभूवाचिरतो वत्स निःस्पृहा तादृशे गृहे ध्यायति भगवद्रूपं यदा ध्यानगोचरं सुधप्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैराग्येण बलीयसां युक्तानुष्ठानजातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन तदात्मानम् आत्मना विश्वतोमुखं स्वानुभूत्या तिरोभूतम् आया गुणाविशेषणं ब्रह्मण्यवस्थितं मधिर्भगवत्यात्मसंश्रये निवृत्तजीवापत्तित्वात् क्षीणक्लेशाप्तनिर्वृतिः नित्यारूढसमाधित्वात् परावृत्तगुणभ्रमां न सस्मार तदात्मानं स्वप्ने दृष्टमिवोदितः तद्देहः परतः पोषो अप्यकृशश्चाद्य सम्भवात् भवौ मलेरवच्छन्नन्न सधूम इव पावकः स्वाङ्गं तपो योगमयं मुक्तकेशं गदाम्बरं दैवगुप्तं न बुबुधे वासुदेव प्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाचिरदः परम् आत्मानं ब्रह्म निर्वाणं भगवन्तम् अवापः तद्विरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्र सा संसिद्धुमुपेयुषी तस्यास्तद्योगविदुद्धम् आर्त्यं मर्त्यमभूस्तरेत् स्तोस्रसां प्रभरा सौम्य सिद्धिदा सिद्धसेविता कपिलोऽपि महायोगी भगवान् पितुराश्रमात् मादरं समुनुज्ञाप्य प्रागुदीचीं दिशं ययौ सिद्धचारणगन्धर्वैर्मुनिभिश्चाप्सरोगणैः स्तूयमानः समुद्रेण दत्तार्हणनिकेतनक आस्ते योगं समास्थाय साङ्ख्याचार्यैरभिष्टुदक त्रयाणामभिलोगानाम् उभशान्त्यै समाहितक एतन्निगदितं ताद यत्पृष्टोऽहं तवानक कपिलस्य च संवादो देवहूत्याश्च पावनक य इदम् अनुशृणोति योऽभिदत्ते कपिलं मुनेर्नममात्मयोगगुह्यं भगवद्गीकृति सुपर्णकेदां विपुलदे भगवत्पदारविन्दम् इति श्रीमद्भागवते महापुराणे वैयासिकाम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलोपाख्याने त्रयीतिंशततमोऽध्यायः समाप्तोऽयं तृतीयस्कन्धः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते। थैंक यू।